संस्कृत शिक्षा विभागः राजस्थानम राज्य संस्कृत शैक्षिक अनुसंधान एवं प्रशिक्षण संस्थान जयपुर राजस्थान। प्रस्तोता अनिल कुमारः सोनी प्राध्यापकः। छात्राः कनिष्ठोपाध्याय कक्षायां भवतां स्वागतम् अस्ति। साहित्यशास्त्रे काव्यशास्त्रालोके प्रथमे भागे अद्य वयं रघुवंशस्य प्रथमं सर्गं पठिष्यामः। वयम् अद्य प्रथमे सर्गे यत् पठामः तस्य पृष्ठसंख्या अत्र लिखिता अस्ति। श्लोकः 12। प्रसंगः। श्लोकेऽस्मिन् महाकविः कालिदासः रघुवंशे उत्पन्नस्य राज्ञः दिलीपस्य सर्वप्रथमं वर्णनं करोति। श्रूयन्तां भवन्तः सर्वे। तदन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुरिन्दुः क्षीरनिधाविव। पुनरेकवारं वदामि। तदन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुरिन्दुः क्षीरनिधाविव। अनन्तरम् अहं पदच्छेदरूपेण अस्य श्लोकस्य उच्चारणं करोमि। तद अन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीपः इति राजा इंदुः क्षीरनिधौ इव। पुनरेकवारं वाचनं कुर्मः। पूर्वम् अहं वदामि, अनन्तरं भवन्तः वदिष्यन्ति। तदन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुः इंदुः क्षीरनिधाविव। अग्रे सरामः। अन्वयः। शुद्धिमती तदन्वये शुद्धिमत्तरः दिलीपः इति राजेन्दुः क्षीरनिधौ इंदुः इव प्रसूतः। राजेन्दुः राजा इंदुः इति राजेन्दुः राजा चंद्रः इति अर्थः। अग्रे सरामः। पदार्थः। शुद्धिमती अत्यंत पवित्र। अत्र संस्कृत शब्दानां पृथक् वर्णम् अस्ति, पुनः हिंदी शब्दानां पृथक् वर्णम् अस्ति। तदन्वये उस सूर्यवंश में शुद्धिमत्तरः अत्यंत पवित्र निष्कलंक दिलीपः दिलीप नाम से प्रसिद्ध इति इस प्रकार राजेन्दुः राजाओं में सर्वश्रेष्ठ, राजाओं में चंद्रमा के समान। राजेन्दुः इसका सीधा शाब्दिक अर्थ तो यह है, और सामान्यतः इसका अर्थ लगेगा राजाओं में चांद के समान, अर्थात राजाओं में सर्वश्रेष्ठ। क्षीरनिधौ क्षीर सागर में, इंदुः चंद्रमा, इव समान, प्रसूतः उत्पन्न हुए, भवन्तः एतेषां पदार्थानां कंठस्थीकरणं कुर्वन्तु। अग्रे सरामः। हिंदी अर्थः। अत्यंत पवित्र उस सूर्यवंशीय परंपरा में अत्यंत पवित्र चरित्र वाले राजाओं में सर्वश्रेष्ठ राजा दिलीप नामक राजा क्षीर सागर में चंद्रमा के समान उत्पन्न हुए। इस अर्थ को समझते हैं।
ध्यान से सुनना। यहाँ तात्पर्य यह है कि रघुवंश जो कि सूर्य के समान पवित्र भी है और सूर्यवंश है। क्षत्रियों के वंश में सूर्यवंशी और चंद्रवंशी परंपरा रही है, तो रघुवंश सूर्यवंशी परंपरा वाला कुल है। तो ऐसे पवित्र सूर्यवंश के निष्कलंक कुल में पवित्र चरित्र वाले राजाओं में भी सर्वश्रेष्ठ राजा दिलीप का जन्म हुआ। कैसे हुआ? जैसे क्षीर सागर से चंद्रमा का जन्म हुआ, वैसे ही उस पवित्र श्रेष्ठ वंश में राजा दिलीप का जन्म हुआ। राजा दिलीप किस वंश की परंपरा के हैं? प्रश्न बनता है तो सूर्यवंशीय परंपरा के हैं। आगे बढ़े। व्याख्या। पर्याय पदानि अत्र शुद्धिमति प्रप्रथमं शुद्धिमति दोष रहिते तदन्वये तस्मिन् वंशे। तदन्वये तात्पर्य तस्मिन् वंशे। शुद्धिमत्तरः अतीव पवित्रः चरित्रयुक्तः। शुद्धिमत्तरः अतिशयेन शुद्धिमान इति शुद्धिमत्तरः। यदि अस्य शब्दस्य व्युत्पत्तिः वयं पश्यामः तदा अतिशयेन शुद्धिमान इति शुद्धिमत्तरः। दिलीपः इति दिलीप नामकः राजा। राजेन्दुः राजा इंदुः इति राजेन्दुः अर्थात नृपेषु चंद्रः। तात्पर्यम् अस्ति नृपेषु श्रेष्ठतमः। क्षीरनिधौ क्षीरसागरे। इंदुः अर्थात चंद्रमा। इव सदृशः। सः दिलीपः राजेन्दुः क्षीरनिधौ इंदुः इव राजा आसीत्। प्रसूतः उत्पन्नः संजातः। भावार्थः दोषरहिते तस्मिन् वंशे तस्मिन् सूर्यवंशीय रघुवंशे अतीव पवित्रः चरित्रयुक्तः दिलीप नामक राजा नृपेषु चंद्रः इव क्षीरसागरे चंद्रमा सदृशः उत्पन्नो अभूत्। अत्र पुनरेकवारं पश्यामः। वदामि सरलार्थरूपेण। यथा क्षीरसागरे चंद्रो जातः तथैव तस्मिन् सूर्यवंशे दिलीपो जातः इति अर्थः। किं सरलार्थं किं? यथा क्षीरसागरे चंद्रो जातः तथा एव तस्मिन् सूर्यवंशीय रघुवंशे दिलीपो जातः। अग्रे सरामः। छन्दः। श्लोकेऽस्मिन् अनुष्टुप् छन्दः अस्ति। किं छन्दः? अनुष्टुप् छन्दः। छन्द शब्दः वस्तुतः नपुंसक लिंगे अस्ति। अस्मात् रूपाणि चलति छन्दः छन्दसि छन्दांसि एवं प्रकारेण। अतः यदि नपुंसक लिंगे अस्ति तदा प्रश्नः कथं भवति? किं छन्दः इति। केचन स्थानेषु कः छन्दः इति लिखितं दृश्यते तन्नोचितम्। अस्मात् किं छन्दः इति शुद्धम् अस्ति। एतस्य छन्दसः लक्षणं पूर्वश्लोके वर्णितम् अस्ति। अत्र अहम् अनुष्टुप् छन्दसः लक्षणं वदामि। श्लोके षष्ठं गुरुर्जेयं सर्वत्र लघुपञ्चमं द्विचतुष्पादयोरस्वं सप्तमं दीर्घमन्ययोः। अलंकार विषये चर्चां कुर्मः। अत्र उपमा अलंकारः अस्ति। कः अलंकारः? उपमा अलंकारः अस्ति। उपमा अलंकारस्य लक्षणं पंचमे मयूखे भवन्तः
चंद्रालोके पठितवन्तः कदाचित्। एकादश कारिकायाम् उपमा अलङ्कारस्य लक्षणम् अस्ति, तत् पठितवन्तः भवन्तः पूर्वमेव। उपमा अलङ्कारस्य लक्षणं वदामि। उपमा यत्र सादृश्य लक्ष्मीर्उल्लसति द्वयोः, हृदये खेलतो रुच्यस्तनभङ्गिस्तनयोरिव। पुनरेकवारं वदामि। उपमा यत्र सादृश्य लक्ष्मीर्उल्लसति द्वयोः, हृदये खेलतो रुच्यस्तनभङ्गिस्तनयोरिव। अग्रे चलामः। विशेषांशः शुद्धिमति। शुद्धिमति अत्र सप्तमी विभक्ति एकवचनम्। श्रूयन्ताम्। अस्य शब्दस्य व्युत्पत्तिः वदामि। शुद्धि अस्य अस्ति इति शुद्धिमान्, तस्मिन् शुद्धिमति। शुद्ध्यर्थक शुद्ध धातोः कृतिन् प्रत्ययः शुद्धिः, अनन्तरं मतुप प्रत्ययः, अनेन शुद्धिमान् इति शब्दः निष्पन्नः। तत्र शुद्धिमान् शब्दे सप्तमी विभक्ति एकवचने शुद्धिमति इति रूप भवति। अग्रे सरामः। अन्वये तदन्वये। तदन्वये अत्र तत् अन्वये तदन्वये। अन्ववायो अन्वयो वंशो गोत्रं चाभिजनं कुलम् इति हलायुधः। अन्वीयते इति अन्वयः, तस्मिन् अन्वये तदन्वये। क्षीरनिधौ अत्रापि सप्तमी विभक्ति एकवचनं। निधीयते अस्मिन् इति निधिः। निधि किं? निधीयते अस्मिन् इति निधिः क्षीरस्य अर्थात दुग्धस्य निधिः इति क्षीरनिधिः। सप्तमी विभक्ति एकवचने तस्मिन् क्षीरनिधौ इति शब्दः निष्पन्नः। अग्रे सरामः। शुद्धिमत्तरः। शुद्धिमत्तरः शब्दः अस्ति अत्र। प्रथमा विभक्ति एकवचनं। शुद्धिमत्तरः अतिशयेन शुद्धिमान् इति शुद्धिमत्तरः। अतिशयेन शुद्धिमान् इति शुद्धिमत्तरः। प्रथमा विभक्तिः एकवचनं। दिलीपः। राम शब्दवत् दिलीपः प्रथमा विभक्तिः एकवचनं। राजेन्दुः। राजा इंदुः इति राजेन्दुः। अग्रे सरामः। इंदुः। इंदुः चंद्रमा इत्यस्य कृते इंदुः इति अत्र उक्तमस्ति। इंदुः अत्र प्रथमा विभक्तिः एकवचनम्। इंदु शब्दे प्रथमा विभक्तिः एकवचनम् इति। विद्यार्थिनः भवन्तः सर्वे स्वपाठ्यपुस्तिकासु कार्यं कृत्वा आनयन्तु। अस्य श्लोकस्य यत्किमपि अत्र लिखितम् अस्ति व्याख्यारूपेण प्रप्रथमं प्रसङ्गं लेखनीयम्, अनन्तरं पद्यं लिखन्तु, अनन्तरं सर्वं यत्किमपि लिखितम् अस्ति हिंदी अर्थं विहाय पुनः पदार्थं विहाय अन्यत् सर्वम् अपि लेखनीयम् अस्ति। स्वपाठ्यपुस्तिकासु लिखन्तु। धन्यवादाः विद्यार्थिनः। धन्यवादाः संस्कृत शिक्षा विभागः, राजस्थान सर्वकारः।